ओम श्री परमात्मने नमः अठास्तम अध्याय ब्रह्म ब्रह्मयोगः अर्जुन उवाच किं तद् ब्रह्म किं अध्यात्मं किं कर्म पुरुषोत्तमः अदिभूतं च किं प्रोगतं अदिदैवं किं मुच्छते अदियज्ञां कथम कोत्रं देहस्मिन्मधुषुदनः प्रियाद काले च कथमं गैयोसी नियतात्मबिहि श्री भगवाच अक्षर ब्रह्म परम स्वभाोध्यात्म उच्चते भूत भावो करो विसर्ग कर्म शिता अदिभूत भावः भाव पुष्शाधिदत मेवात्र देहे देह भृतांबर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तम तमैवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मा संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुषाशितारम् अणोरणीया समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवरणं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् स तं परं पुरुषमुपैति दिव्यम् यदच्छरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत् पदं सङ्ग्रहेण प्रवच्छे सर्वद्वाराणि संयम्य हृदि निरुध्य च मूर्ध्न्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरम् ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहम् शयाति परमां गतिम् अनन्य चेतस सततम् यो मामस्मरति नित्यशः तस्याहं शुलवः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम शाश्वतम नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आ पुनरावरति पुनरावर्ति नोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अर्ह विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदु जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रवन्त्य रागमे रात्र्यागमे प्रलीयन्ते तत्रैवा व्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वसः पार्थ रागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु सु, नश्यत्सु न विनश्यति अव्यक्तोच्छर इत्युक्तस्त तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तः स्थाने भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातः यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिर शुक्ल ष्मा उत्तरायण त्र प्रयाता गति धूमो रात्रिस्तः कृष्ण षणमासा दक्षिणा त्र चांद्रमसम ज्योतिर्योगी प्राप्य निवर्तते शुक्ल कृष्ण गति जगतः साश्वते मते एकया यात्नव्रत्तिम अन्यया वर्तते पुनः नैते श्रति पार्थ जानन योगी मुयते कश्चन तस्मा सर्वेसु कालेसु योगयुक्तो भव अर्जुन वेदे सुयग्गे सुतप सुचैव दाने सुयत्पलम् प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाध्यम् अर्योम् तस्सद इति श्रीमद् भगवत गीता सूपने सत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे अचर ब्रह्म योगो नामष्टमो अध्यायः श्री कृष्णार्पणमस्तु